अथ श्रीमन्नारायणीयम् षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम् इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजा त्वद्राजः त्वद्भक्तात्मा चन्दनात्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमादित्यकामम् कुम्भोद्भूतिः संवृतक्रोध भारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत् स्मृतिव्यक्तिधन्यम् दुग्धाम्भोदे धर्म दुग्धाम्बोधेर्मध्यभाजित्रिकूटे क्रीडञ्चैले यूथपोयौ वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेना दिव्यदेशत्वशक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां युद्धैः सार्धं त्वत्पृणोभिरेमे यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे ऊहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोऽपि स्वकानाम् त्वत्सेवाया वैभवादुर्निरोधं युध्यन्तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं यथास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्टम् स्तोत्रं श्रेष्ठं सोन्वगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाध्ययेनाहिमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगा तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन्मुक्तशापे सहस्ते त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तं त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनन्तेन सार्धं गतस्त्वं धिष्णौ विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् क्षीराब्धिमदने कूर्मावतारवर्णनम्
सप्तविंशतितमं दशकम् दूर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रम् काक्षान्तिस्त्वदितरदेवतांशजानां शापेन पृथितजरे धनिच्चरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु सर्वाध्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तु तमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादिति जकुलैर्विद्धाय सन्धिं पीयूषं परमधतेति पर्यशास्त्वं सन्धानं कृतवति दानवैः सुरौघे मन्धानन्नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवो द्वहन् खगेन्द्रे सद्यस्तौ विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिं वरत्रां पाथोदौ विनिहित सर्वबीजजाले प्रारब्धे मद्धनविधौ सुरासुरैस्थैः व्याजा त्वं भुजगमुखे करोत्सुरारीन् क्षुब्धा क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी खमठतनुं कठोरपृष्ठां वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधे कुपुरगतेन वर्ष्मणा त्वं निर्मघ्नं क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेधुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे वैवश्यं परिशयमन्नभिवृद्धस्तान् उद्धामभ्रमणजवोन्मत्करीन्द्र न्यैषैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदा दुर्धान्तानुनूरुपात्तपुष्पवर्षा दैत्यौघे भुजगमुखा नीलेन तप्ते तेने तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमि नक्रचक्रवाले तत्राप्तौ चिरमधिथेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धमदने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् अष्टाविंशतितमं दशकम् अमृतमदने
कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनम् च गरलन्तरलानलं पुरस्तात् झलधेरुद्विजकालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमथः सुसुरासुरेषु जाता सुरभिस्तामृषिशून्यथा स्त्रितामन् अयरत्नमभूदधे भरत्नम् द्युतरुश्चाप्सरसः सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यौविलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठ हि काव्यतारेत् सकलोपहृताभिशेषणीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्ध त्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्तामरादयोन्वभूषन् वर्णस्रजमात्तभृङ्गनादं ददती दधती सा कुचकुम्भमन्दयाना पदसिञ्जितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससादा गिरिशद्रुविणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानिथैनां भुवनानां जननीमनन्य भावां त्वदुरो विलसत्तदीक्षणश्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरीरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनम् चेति अष्टाविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकोनत्रिंशत्तमं दशकं देवानाममृतोपलब्धिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं भरत्सु दैत्येषु दानशरणाननुनीय देवान् सद्यस्तिरोदति देव भवत्प्रभावात् उद्यस्य योध्यकलः दितिजा बभूवुः उद्धच्छतस्तव
तव करादमृतं हरत्सु दैतेषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधि देव भवत्प्रभावा उद्यस्य योध्यकलहादितिजा बभूवुः श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रतुयस्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारु भरागविवशान् अभियाचतो मून् विश्वस्य ते मयि कथङ्कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानि मोधात्सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेव दैत्याः लीलाविलासगतिभिः समुदा सुधां ताम् अस्मास्वियं प्रणयनीत्यसुरेषु तेषु जोषं स्थितेष्वध्वसमाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्धानुमर्धपरिपीतसुधौ व्यलपीः त्वत्तत्सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेधमूर्च्छथिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमथमालिमुखाञ्जघन्ता शक्रो जघानबलिजम्भ बलान् सपाकान् शुष्कर्तदुष्करवधेन मुचौ चलूने फेनेन नारदगिरान्यरुणो रणन्त्वम् योषावपुर्धनु जमोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समङ्गिरिजया च गतः पदन्ते स्तुत्वा ब्रवीद अभिमतं त्वमधोतिरो हा हा आरामसि धीमनि च कन्दुकघातलीलालोलायमानन नयनाङ्कमनीं मनोभ्यां त्वामीश वीक्ष्य विगलध्वसनां मनोभूवेगादनङ्ग रिपुरङ्गसमालिलिङ्ग भूयोऽपि विधृतवतीमुपधाव्य देवः वीर्यप्रमोक्षविकसत् परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववात निकेतनाथ इति श्रीमन्नारायणीयं देवानाममृतोपलब्धिप्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अतः श्रीमन्नारायणीयं त्रिंशत्तमं दशकं वामनावतारवर्णनम् शक्रेण संयति हतोऽपि बलेर्महात्मा शुक्रेण जीविततनुकृतिवर्धितोष्णा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोकीं चक्रे वशे स तव चक्रमुखाद भीतः पुत्रादिदर्शनवशाददितिर्विषण्णा टङ्काश्यपन्निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि प्रयोव्रताख्यं सा द्वादशाहमचर त्वयि भक्तिमाद्या
भक्तिपूर्णा तस्यावधौ त्वयि निलीनमुक्तेरमुष्या श्यामश्चतुर्भुज स्वयमा विरासीः नम्राञ्चतामिह भवत्तनयो भवेयम् गोप्यम् अदीक्षिणमिति प्रलपन्नयासीः त्वङ्काशपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपम् सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्य घोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वन्तः क्षणे पटुतमौ पटुरूपमाथाः तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्ष वलयादिभिरज्यमानः देदीप्यमानवपुरीशकृताग्निकार्यः त्वं प्रार्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भाविमहिमोचितगौरवं प्राप् व्यावृण्वतेव धरणीं चलयन्नयासेः छत्रं परोष्मतिरणार्थमिवादधानः दण्डं च दानवजनेष्विव सन्निधातुम् तान्नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वयि रुचा तव रुद्रनेत्रैः भास्वान् किमेष दहनो सनत्कुमारः योगीनुकूयमतिशुक्रमुखैः शशङ्खे आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृति परिनिज्य पादौ तत्तो यमन्वद्धृतमूर्धनितीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनुतदिनन्दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यम् स त्वौ विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकत्रिंशत्तमं दशकं बलिहरणतर्पवर्णनम् प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नजितरचयन्नञ्जलिं सञ्जगादा मत्तः किन्ते समभिलषितौ विप्रसूनो वदत्वम् वित्तं भक्तं भवनमवनीद् वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिद्धत्वम् सर्वं देहीतु निगदिते कस्य ह्यास्यन्न वा स्यात्
सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिह कैयाचसे बालिशस्त्वं सर्वां भूमिर्वृण किममुनेत्यालपत् त्वां सतृप्यन् यस्माद्दर्पात्रिपदपरिपूर्थ्य क्षमः क्षेपवादान् बन्धं चासावग मदतदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैनापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामे तथोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तम् मादेयं हरिरयमिति व्यक्तमेव बभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं ध्यास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजतयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि प्रार्पयत्तोयपूर्वं निस्सन्देहं दितिकुलपुत दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुर्षयः सामराप पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृद्धवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतो एरसि जदपुनाद्य जल्लौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननुते खेचरैरुत्सवेऽस्मिन् भेरीन्निघ्नन् भुवनमचरजाम्बवान् भक्तिशाली तावद्धैत्यास्तवनुमतिमृते भक्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीकन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पौ वदन्तं प्रह्लादस्त्वं स्वयमुपगतो मानयन्न स्ववीत्वाम् दर्पोच्छिच्छयै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते लोकस्ते स्तुत्रिदव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिन्तं विप्रैः सन्तानितमखबरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनं पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखः ब्रह्ममुखाधृतेषु वेदेष्वधित्स किल मत्स्य रूपं सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिता कृतस्त्वम्
धृष्यथा कश्चन बालमीनः क्षिप्तञ्जले चकितौ विलोक्य निन्येम्बुपात्रेण मुनिः स्वगेहम् स्वल्पैरहोभिः कलशीं च कूपम् वापीं सरश्चानशिषे विभो त्वम् योगप्रभावाद्भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्ठो मुना कल्पदिदृक्षुमेनं सप्ताहमस्वेति वधन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारि युद्धूनमानः शरणय्ययौ त्वाम् धरां त्वदा देशकरीमवाप्तां नौ रूपिणीमारुरुस्तदा ते तत्कम्पकम्प्रेषु जतेषु भूयः त्वमम्बुधेराविरभूर्महीयान् दशाकृतीयौ जनलक्षदीर्घाम् दधानमुच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्टामुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाया प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तम् वैवस्वताख्यम् अनुमादधानः क्रोधादयग्रीवमभिद्रुतो स्वतुङ्गशृङ्गक्ष तवक्षसन्तं स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।